नमस्करोमि, अहं प्रणमामि। भवन्तः मन्ये केचन उपतिष्ठन्ते, अत्र किम् एनाहं निश्चिनोमि। अद्य विश्व संस्कृत कुटुंबकम् इति आमुखपटले संस्कृत सप्ताह समारोहः यः आयोज्यमानः वर्तते। तस्य क्रमे अद्य नवदेहली स्थानां आचार्य प्रवर रमाकांत शुक्ल महोदयानां व्याख्यानं समायोजितम् आसीत्। परञ्च केनचित् कारणेन ते अद्य नोपतिष्ठन्ते। एतादृशी सूचना डॉक्टर चंद्रकांत दत्त शुक्ल महोदयेन किंचित् कालात् पूर्वं प्रेषिता, मया साकं वार्ता विहिता यत् तैः महोदयैः शुक्ल महोदयैः साकं दूरध्वनिना कश्चित् सम्पर्कः नाजायत। तस्मात् तेषां यः अद्य भाषणक्रमः आयोज्यमानः आसीत् तत्र ते मन्ये व्यस्ततावशात् केनचिदपि वा कारणेन अद्य नोपतिष्ठन्ते। अतः अहं निवेदितः तदर्थं यत् परह्यः मन्ये मम भाषणं यदा योजितम् आसीत् नेटवर्क बाधया तत् कदाचित् मया तत्र वक्तुं नापार्यत। तस्मात् मया किंचित् अद्य वक्तव्यं, यतोहि संस्कृत सप्ताह क्रमः प्रचलति, तस्य विच्छेदो न भवेत्। एवं चंद्रकांत दत्त शुक्ल महोदयाः उपतिष्ठन्ते। मन्ये अन्येपि विद्वांसः सुहृदवर्याः संस्कृत प्रचारकाः संस्कृत शोध छात्राः संस्कृतानुरागिणः विदुष्यः संस्कृत युवानः अग्रे मन्ये अस्मिन् क्रमे उपस्थास्यन्ति एवं अहं विश्वसिमि। भवन्तः जानन्ति यत् अद्य मया स्मर्यते यत् पूर्वं मन्ये 20 वर्षेभ्यः प्राक् यथा संस्कृत प्रचारकाः विद्यार्थिनः संस्कृतानुरागिणः येन श्रद्धाभावेन तावत् संस्कृत प्रचारे आरमन्त, अद्य तदपेक्षया नूनम् अस्माकं युवानः, केचन कनिष्ठाः केचन वरिष्ठाः, विश्वविद्यालयेषु महाविद्यालयेषु विराजमानाः युवानः, वरिष्ठाः, प्रेष्ठाश्च तावत् अनवरतं संस्कृत प्रचारे दत्तावधाना दरीदृश्यन्ते। वाराणसी संस्कृत राजधानी वर्तते इति भवन्तः जानन्ति। वाराणस्यां नैके तावत् शास्त्राधिकाराः, नैके महान्तः विद्वांसः पंडिताः संस्कृत क्षेत्रे अभवन्।
यथा बद्रीनाथ शुक्ल महोदयाः पट्टाभिराम शास्त्रिणः तत्र विद्वांसः आसन् एवं तावत् श्रीराम पांडे महोदयाः अपि सीताराम शास्त्रिणः तत्र काशी हिंदू विश्वविद्यालये बटुकनाथ शास्त्री खिस्ते महाभागाः आसन् रतिनाथ झा महोदयाः उद्भटाः पंडिताः तावत् एते शशिधर मिश्राः अभिनव पाणिनिस्वरूपाः संपूर्णानंद संस्कृत विश्वविद्यालयस्य विद्वांसः रामप्रसाद त्रिपाठिनः देवस्वरूप मिश्र महाभागाः नैके मया साक्षात्कृताः तावत् एते पंडिताः ये शास्त्रालोडने नितरां तावत् व्यापृताः आसन्। तथैव संस्कृत प्रचारे अद्य तावत् चंद्रकांत दत्त शुक्ल महोदयाः तत्र मुंबईतः मदन मोहन झा महोदयाः ये संस्कृतं भारतम् इति आमुखपटलं तावत् संस्थाप्य सम्यक् रूपेण तत्र संस्कृत प्रचारे नितरां दत्तावधानाः वर्तन्ते। तथैव अरे महोदयाः गणना न कर्तुं शक्यते किं कथयन्ति भवन्तः। भूयांशः तावत् नैके संस्कृत प्रचारकाः अद्य यदि निज बलस्य सम्यक् रूपेण तावत् प्रयोगं कुर्वन्तु एवं च अन्ये तावत् प्रेष्ठाः वरिष्ठाश्च विद्वांसाः यदि तान् प्रोत्साहयन्तु परिमण्डयन्तु तेषां साहाय्यं तावत् कुर्वन्तु तर्हि भवन्तः नूनं तावत् विश्वसन्तु यत् गेहे गेहे मुखे मुखे तावत् संस्कृतं भाष्यमाणं दृश्येत। अद्य कोऽपि कार्यक्रमः अस्माभिः प्रारभ्यते तर्हि नूनं तत्र तावत् नैकाः बाधाः उपतिष्ठन्ते। एतत्तु सत्यं वर्तते। यतोहि साम्प्रतं वैज्ञानिकं युगं प्रचलति। मया यः अनुभूतं साक्षात् अहमासं किं भवति कंप्यूटर ऑपरेटर कृते तत्र मम विश्वविद्यालये तत्र लिखित परीक्षा जायमाना आसीत्। अरे महोदय बीटेक भवति जानन्ति भवन्तः बीटेक समुत्तीर्णाः नैके प्रतिभावन्तः छात्राः तावत् तत्र आगच्छन् परीक्षायां काचित् वार्तापि मदीया संजाता। तदा अहम् अत्यन्तं प्रभावितः अभवम्। व्यचारयं नूनं बच्मि मैं अभी राकेश थोड़ा व्यस्त हैं आधा घंटा हाँ पश्चात आधा घंटे बाद मिलेंगे। हाँ अहम व्यचारयं यत् तावत् कदाचित् एते छात्राः रसायन विज्ञानस्य टेक्निकल विद्यायाः यदि एते छात्राः कदाचित् संस्कृतम् अधीयानाः स्युः तर्हि नूनं तावत् संस्कृत भाषायां यद् विज्ञानं वर्तते रसायन विज्ञानं वर्तते शिल्प विज्ञानं वर्तते भौतिक विज्ञानं वर्तते तद् विज्ञानोन्मेषणं एते नूनं तावत् सम्यक् रूपेण अध्यकरिष्यन्। परञ्च तादृशाः प्रतिभावन्तः विज्ञान विषयकाः छात्राः साम्प्रतं संस्कृतक्षेत्रे न वर्तन्ते। इयमपि काचिन् न्यूनता मया तावत् सम्यक् रूपेण अन्वभूयत। यतोहि युगस्य यद् आवश्यकत्वं भवति युगस्य याः अपेक्षाः भवन्ति ताः अपेक्षाः यदि कयाचिदपि भाषया केनचिदपि साहित्येन तावत् सम्यक् रूपेण न विधीयते तदा तावत् तत्र भाषायाः तत्साहित्यस्य च तावत् प्रचारः न भवति। यथा लक्ष्मणपुरस्थाः उत्तर प्रदेश संस्कृत संस्थानस्य जगदानंद झा महोदयाः तावत् सम्यक् रूपेण वैज्ञानिक दृष्ट्या तावत् संस्कृते ते कार्यं कुर्वन्ति अनुशीलयन्ति एवं च अभिनव शिल्पान् मध्ये मध्ये तावत् रचयित्वा ते तावत् उपस्थापयन्ति। तस्मात् अपि तावत् संस्कृत भाषायाः तत्र महान् कश्चित् उपकारः जायते। तर्हि मया अत्र अस्मिन् मञ्चे एवं उच्यते यत् अस्माकं क्षेत्रे
संस्कृत क्षेत्रे छात्राणाम् उपस्थितेः अभावः तु दृश्यते एव। तस्मादेव कारणात् तावत् संस्कृत पाठशाला उत्तर प्रदेशीयाः वर्तमान प्रान्तीय सर्वकारेण पिधीयमानाः सन्ति। एतत् सूचना सर्वैः तावत् अधिगता वर्तते। तर्हि विचारयन्तु भवन्तः सम्यक् रूपेण यथार्थ रूपेण एकेन केनचित् विदुषा युवकेन जनेन तावत् विदुष्या वा महिलया वा तावत् किंचित संस्कृत कार्यं विधाय संस्कृतं पातुं न शक्यते, संस्कृतं प्रचारयितुं न शक्यते यावत् अस्माकं सामूहिकी मित्रता न भवति। अहम् इदमपि तावत् उद्घाटयितुम् इच्छामि, नास्ति कश्चित् संकोच लेशो मम महोदय। किं केचित् युवानः केचित् प्रचारकाः तावत् अहं तु मया न कथनीयम् अस्मिन् मञ्चे, तथापि कदाचित् किञ्चित् वैमनस्यम् अनुभूयते तेषु विद्वत्सु। वैमनस्याच्च तावत् सामूहिकरूपेण अस्माभिः किमपि संस्कृत प्रचार कार्यं कर्तुं न पार्यते, इदमपि एकं कष्टं वर्तते मयनीयम्। एकतः भवन्तः कथयन्ति मित्रस्य मा चक्षुका सर्वाणि भूतानि समीक्षन्तां मा मित्रस्याहं चक्षुका सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुका समीक्षामहे। एकतः तु तावत् वेदमन्त्रैः तावत् मित्रता उद्घोष्यमाणा वर्तते तत्र भवद्भिः। अन्यतस्तत्र तावत् वर्गवादः विधीयते, कदाचित् प्रान्तवादः कदाचित् विधीयते। अरे अल्पीयांशाः अत्यन्तम् अल्पीयांशाः कार्यरताः केचन मेधाविनः केचन प्रचारकाः केचन सर्वतोभावेन समर्पिताः युवानः यदि संस्कृत क्षेत्रे तावत् लभ्यन्ते ते श्रद्धाभावेन आत्मानं समर्प्य तावत् सम्यक् रूपेण संस्कृतं स्थापयितुं कामयन्ते, तर्हि भवन्तस्तत्र साहाय्यं कथं नाचरन्ति? भवन्तस्तावत् तान् कथं न प्रोत्साहयन्ति, कथं न संवर्धयन्ति? ते अहं कथयामि अधिमञ्चं तावत् आनीय तावत् सर्वेषां समक्षं ते अभिनन्दनीयाः वर्धापनीयाश्च। ते तेषामेव माध्यमेन तावत् अस्माभिः संस्कृतस्य व्यापकत्वम् अत्र स्थापयितुं शक्यते। यथा अरविंद तिवारी सामान्यः संस्कृत प्रचारकः, सार्वभौम संस्कृत प्रचार संस्थानीयः वासुदेव द्विवेदी शास्त्रीणाम् अन्तेवासी वर्तते। अवलोक्यताम् एकस्मिन् तावत् विद्यालये मेरठ किं मण्डले तत्र मेरठ मण्डले अध्यापयन् सा कियत् कार्यं करोति, नैकानि काव्यानि प्रकाशयति, प्रतिदिनं लिखति, संस्कृत प्रचार योजनाः निर्माति, एवं च तत्र तावत् स्वीय संसाधनैः यावद्भिरपि तावत् संसाधनैः समर्पितो वर्तते। चंद्रकांत दत्त शुक्ल महोदयाः तावत् अहं काश्याम् अवलोकयामि, अहं तावत् साक्षी चेता अहं वर्ते। यत् ते चातुर्वेद संस्कृत संस्थान माध्यमेन संस्कृत साहित्य बाल साहित्यं प्रकाशयन्ति, प्रतियोगिताः आयोजयन्ति, संस्कृत तावत् प्रतिमण्डलं किं कथयामि विदेशं वा गत्वा तत्र ते संस्कृतं प्रचारयन्ति, तेषां किञ्चित् दलं वर्तते। तथैव मदन मोहन झा महोदयेन संस्कृतं भारतम् इति आमुख पटल माध्यमेन तावत् संस्कृत तत्र शास्त्रालोचनं व्याख्यानमालाया आयोजिता वर्तते। अहमपि तत्र व्याख्यानम् अददां, नैकानि तावत् समीचीनानि व्याख्यानानि तत्र सञ्जातानि। तर्हि एवं तत्र लोकभाषा प्रचार समिति उत्कल क्षेत्रे वर्तते, भवन्तः जानन्ति। तथैव अत्र विश्व संस्कृत प्रतिष्ठानम् आसीत् रामनगरे, तदपि कार्यरतम् अस्ति। एवं च अस्माकं सार्वभौम संस्कृत प्रचार संस्थानम् अपि तथैव वर्तते, उत्तर प्रदेश संस्कृत संस्थानं चापि वर्तते। तेन संस्थानेन संस्कृत प्रशिक्षणानि आयोज्यन्ते। संस्कृत भारती संस्थयापि तावत् महनीयं कार्यम् आयोज्यते। किन्तु भवन्तः निश्चिन्वन्तु तावत् यत् एतावता अनेन कार्येण अस्माभिः दृश्यते यत्
संस्कृताध्ययनं प्रति छात्राणां यूनां महिलानां कन्यकानाम् आकर्षणं स्यात् तर्हि एतावता तावत् आकर्षणं यथापेक्षितम् आकर्षणं जायमानं न दृश्यते। परञ्च एवमपि नास्ति यत् संस्कृतक्षेत्रे अभिनव साहित्यं प्रकाश्यमानं वर्तते, कविता संग्रहाः नैके प्रकाश्यमानाः सन्ति, संस्कृत पत्रपत्रिकाश्चापि तावत् प्रकाश्यमानाः वर्तन्ते। अत्र कापि संशीतिः नास्ति, कार्यं तु जायमानं वर्तते, किन्तु साम्प्रतं युगानुरूपं तावत् युगापेक्षि कार्यं साम्प्रतम् अस्माभिः न दृश्यते। तथा संतोषा वह स्थितिस्तु तावत् अस्माभिः न कथयितुं शक्यते। मया स्मर्यते उत्तर प्रदेश संस्कृत अकादमी यदा आसीत् तदा तत्र वार्षिकोत्सव कार्यक्रमाः तावत् भवन्ति स्म। अहं बहुशः तदानीं तावत् रवीन्द्रालये नैकेषु कार्यक्रमेषु अहम् उपस्थितः आसम् वासुदेव द्विवेदी गुरुमहोदयैः सह। तर्हि संस्कृत प्रचार विषये तत्र गोष्ठ्याः संजायमानाः आसन्। नैके उद्भटाः विद्वांसाः तत्र आगत्य तावत् संस्कृत प्रचारक भाषणानि, संस्कृत प्रचारोपयोगी वक्तव्यानि तावत् प्राददुः। तर्हि एवं स्थितौ संस्कृत प्रचारतः संस्कृत प्रचारे येषां यूनां साम्प्रतं योगदानं साक्षात् दृश्यते, तद् योगदानं प्रेष्ठैः अधिकारिभिः विद्वद्भिः उत्तर प्रदेश संस्कृत संस्थानेन एवं च ये केचन तावत् शीर्षपदे शीर्षाधिकारे विराजमानाः विद्वांसाः सन्ति, ते विद्वांसाः नूनं सर्वतो भावेन सर्वथा प्रथमं संस्कृत प्रचारकान् तावत् प्रोत्साहयन्तु, वर्धयन्तु अग्रे। एवं च तेषां माध्यमे तेभ्यः संसाधनानि दत्त्वा प्रचारयोजनाः दत्त्वा यदि एतादृश संस्कृत प्रचार संस्थानानि तावत् यदि तेषाम् उपयोगं कुर्वन्ति तर्हि नूनं संस्कृत भाषा प्रचारिता भवेत्। अद्य प्रश्नः भवति यत् संस्कृतं किमर्थं पठनीयं, किमर्थं संस्कृतं पठ्येत, संस्कृताध्ययनेन को लाभः अस्माकं जनजीवने संस्कृतेन तावत् किं वैशिष्ट्यं तावत् आधापयितुं शक्यते। एवं नैके प्रश्नाः उपतिष्ठन्ते। तर्हि मया तु एतदेव उच्यते यत् संस्कृत तत्र महाभाष्ये कथितं शब्द प्रकृतिरपभ्रंशः। जानन्तु भवन्तः, शब्द प्रकृतिरपभ्रंशः अर्थात् शब्दः प्रकृतिः अस्ति, एवं च अपभ्रंशः यः भवति तर्हि अपभ्रंश निवारकम् एवं शब्द संस्कारकं संस्कृतमेव आदौ कथयितुं शक्यते। अर्थात् संस्कृत भाषया एव सर्वाः भाषाः संस्क्रियन्ते, व्युत्पाद्यन्ते, परिपोष्यन्ते, परिमण्ड्यन्ते संस्कृत भाषया। कथनकारं तावत् एवं महत्वाधायक संस्कृतस्य कृते शासनेन तावत् किमपि योगदानं परिपोषणं वा न विधीयते इत्यपि एकः प्रश्नः वर्तते। तर्हि तदर्थं दिल्लीतः आदाय सर्वेषु प्रान्तेषु तावत् यावन्तः उच्चैस्तमाः ये विद्वांसः वर्तन्ते तेषु तावत् तत्र सामूहिकी शक्तिः काचित् अपेक्षते। अर्थात् ते परस्परं मिलन्तु, आकारयन्तु। एवं न भवेत् यदा चन्द्रकान्त दत्त शुक्ल महोदयः कथयेत् तदैव कश्चित् तावत् व्याख्यानं कुर्यात्। स्वयमेव शुक्ल महोदयम् अथवा स्वयमेव मदन मोहन झा महोदयं विद्वांसः सूचयेयुः अहम् अस्मिन् विषये वक्तुं कामये, तदा तैः तावत् सम्यक् रूपेण मंस्यते। एवं च उत्साहपूर्वकं सोत्साहं स्वीकरिष्यते। ओ स्वयमेव संस्कृत प्रचारकाः, स्वयमेव संस्कृत व्याख्यान प्रदातारः उपतिष्ठन्ते,
तर्हि अस्माकं बृहत् दलं तावत् वर्तते संस्कृतज्ञानां। तर्हि एवं स्थितौ अस्माकं सामूहिकी शक्तिः तावत् अपेक्षते यत् सर्वेष्वपि प्रान्तेषु ये केचन संस्कृतप्रचारकार्यकर्तारः वर्तन्ते तेषु तावत् तेषां सम्बन्धः परस्परं सम्बन्धः स्यात्, मधुरः सम्बन्धः स्यात्, प्रीतिः स्यात्, एवं सर्वे सम्भूय प्रतिप्रदेशं तावत् कार्यक्रमान् विदध्युः, तदा संस्कृतस्य एवं च प्रतिप्रदेशं तत्रत्यं शासनं तावत् अनुरुन्ध्य अस्माभिः तत्र संस्कृतप्रचाराय एवं द्वितीयभाषात्वेन संस्कृतयोजनाय अस्माभिः एकं दलं निर्मेयं। तेन दलेन तावत् सर्वकारेण साकं सम्बन्धाः कार्याः ये सर्वकारीयाः अधिकारिणः सन्ति ते निवेदनीयाः अस्माभिः तावत् यत् संस्कृतभाषा सम्पूर्णस्यापि प्राच्यवाङ्मयस्य तावत् आदिभाषा वर्तते। अस्यामेव भाषायां आदिकाव्यं वर्तते, चत्वारः वेदाः सन्ति, पुराणानि सन्ति, उपन्यासाः सन्ति, विज्ञानम् अस्ति, एवं च सर्वाः अपि 14 विद्याः संस्कृतभाषायामेव वर्तन्ते, संक्षेपेण उच्यते। तर्हि एतादृश्याः संस्कृतभाषायाः भवतां देशे प्रदेशे वा तावत् उपेक्षा वर्तते, महत् कष्टकरम् एतत्। तर्हि अस्माभिः तत्र कश्चित् तावत् साम्प्रतं जनोपयोगी कश्चित् पाठ्यक्रमः, सरलः पाठ्यक्रमः, यः तावत् दैनिकावश्यकता प्रपूरकः पाठ्यक्रमः अस्माभिः कश्चित् अनुसन्धेयः एवं च योजनीयः। येन पाठ्यक्रमेण तावत् सर्वेपि ये छात्राः परीक्षासु वर्तन्ते, टेक्निकल परीक्षाः वा भवन्तु, कलात्मिक्यः परीक्षाः वा भवन्तु, तासु सर्वास्वपि परीक्षासु तावत् कश्चन एवं विधः उपयोगी पाठ्यक्रमः यः भवेत् सः अनिवार्यतया तत्र अस्माभिः योजनीयः। तर्हि तत्र पाठ्यक्रम निर्मातारः अपि अपेक्षन्ते अस्माकं क्षेत्रे। एवं च ये संस्कृतशास्त्राणि जानन्ति तेषां शास्त्राणां वैज्ञानिकं महत्त्वं ये विदन्ति, ये तावत् विज्ञानम् अपि रसायन विज्ञानादिकम् अपि किञ्चित् ये अपठन् जानन्ति वा, ते ततः तावत् रत्नानि उन्मथ्य तावत् निस्सारयन्तु। येन च तावत् अस्माभिः कश्चित् प्रभावकारी पाठ्यक्रमः तत्र सर्वकारस्य समक्षम् उपस्थापयितुं शक्येत। तर्हि एवं यदि एवं च गतेषु पंचसु वर्षसु तावत् का प्रगतिः संस्कृतस्य संजाता इत्यपि विषये भवद्भिः विचारणीयम्। अस्माभिः संस्कृत सप्ताह कार्यक्रमः आयोज्यते, संस्कृत दिवसः आयोज्यते, नैकाः राष्ट्रीय संगोष्ठ्यः सम्पद्यन्ते, UGC द्वारा तावत् प्रवर्तमानाः प्रत्येकं विश्वविद्यालयेषु महाविद्यालयेषु इंटर्विद्यालयेष्वपि तावत् संगोष्ठ्याः सञ्चाल्यन्ते, तत्र शोधपत्राणि शोधच्छात्रैः प्रस्तूयन्ते। तेन कः लाभः भवति इत्यपि विचारणीयं। किं तेन संस्कृतस्य काचित् अभिवृद्धिः भवति, अथवा तत्र केचन नवीनाः विषयाः आयान्ति, अथवा तत्र संस्कृतस्य काचित् एतादृशी उपयोगिता समायाति याम् उपयोगितां संभाव्य जनाः संस्कृताध्ययने प्रवर्तेरन्। तर्हि एवं तत् अस्माभिः तावत् संस्कृताध्ययनदृष्ट्या कश्चित् विचारः करणीयः। केन प्रकारेण अद्यतनाः युवानः, बालाः, महिलाः, विदुष्याः विविध विषयेषु तावत् कार्यरताः ये सदस्याः ते कथं कार्यम् अस्माभिः प्रभावेरन्। तर्हि अस्मिन् विषये बहुशः तावत् चिन्तनं करणीयम् अस्ति। केवलं महोदय शोधकार्येण, कविता संग्रह प्रकाशनेन, एवं च गोष्ठी संपादनेन, व्याख्यानायोजनेन, कवि सम्मेलनायोजनेन तावत् संस्कृतस्य अपेक्षितः उपकारः न संभाव्यते इति मदीया दृष्टिः वर्तते।
यावत् तावत् प्रत्येकं जनः संस्कृतं न जानाति किं नाम संस्कृतं वर्तते, संस्कृते के विषयाः सन्ति, संस्कृतम् अस्माभिः कथं पठ्येत, संस्कृताध्ययनेन अस्माकं जीवने के लाभाः सन्ति, ये संस्कृतं न जानन्ति तेपि तावत् उच्चपदस्थाः सन्ति, संस्कारवन्तः सन्ति, ते आलोचकाः सन्ति, सम्यक् रूपेण ते तावत् शास्त्रीय विषयेष्वपि तावत् लिखन्ति, परञ्च ते संस्कृत भाषां न जानन्ति। भवतु नाम तेन किम्। अतः एतदेव अहं वच्मि यत् अस्माकं सर्वेपि संस्कृतप्रचारकाः धन्यवादार्हाः सन्ति। ये अस्मिन् क्षेत्रे प्रतिवर्षं तावत् संस्कृतप्रचारे, संस्कृतालोडने एवं संस्कृत कार्यक्रम संचालने नितरां दत्तावधानाः सन्ति। तदर्थं तावत् मया येषां विदुषाम् अत्र नामानि कीर्तितानि सन्ति, ते सर्वेपि विद्वांसः, सुकवयः, युवानः धन्यवादार्हाः सन्ति यत् एवमेव इतोप्यधिकं तावत् ते संस्कृतं प्रचारयन्तु। एवं च ये यावन्तोऽपि विद्वांसः, अधिकृताः विद्वांसः, सुयोग्याः विद्वांसः यत्र तत्र तावत् विश्वविद्यालयेषु कार्यरताः सन्ति, तान् सर्वान् विदुषः आकारयन्तु, समायोजयन्तु, एवं च आकारं तान् विदुषः सम्यक् रूपेण तावत् अधिमञ्चम् आनयन्तु। तत्र वर्गवादः न स्यात्, तत्र क्षेत्रभावना न स्यात्, तत्र जातिवादः न स्यात्, तत्र भाषावादः अपि तावत् प्रतिप्रान्तं न भवेत्। संस्कृतं तु तावत् सर्वेषां सहृदयानां भाषा वर्तते। तत्र कस्यचिदपि प्रदेशस्य नाम नास्ति संस्कृतेन सह। सा तु तावत् संस्कारयति, आत्मानं संस्कारयति, सः परिष्करोति सा। तर्हि न सा तमिल भाषा, कन्नड़ भाषा, तेलुगु भाषा, बंग भाषावत् तावत् तथा भाषा नास्ति, देवभाषा वर्तते। अतः देवभाषायाः अस्याः अस्माकं भारते सर्वप्रथमं स्थानं भवेत्। प्रत्येकं प्रान्ते तावत् संस्कृतम् अधीयमानं स्यात्। एवं च ये संस्कृताध्यापकाः सन्ति ते मया भूयास् तावत् निवेद्यन्ते यत् ते संस्कृत माध्यमेनैव तावत् निच्छात्रान् पाठयन्तु। यदि तेषां छात्राः संस्कृतेन स्वपरिचयं दातुं न क्षमन्ते, ते स्वाभिप्रायं स्ववक्तव्यं संस्कृतेन दातुं न शक्नुवन्ति, तर्हि संस्कृताध्ययनेन को लाभः। यदि भाषा न श्रूयते, भवतां महाविद्यालये भवतां BA MA कक्षासु शास्त्री आचार्य कक्षास्वपि तावत् यदि ते संस्कृत माध्यमेन न वदन्ति तर्हि कथं कारं संस्कृतस्य प्रगतिः भविष्यति, कः ज्ञास्यति यत् संस्कृतस्य किं स्वरूपं वर्तते महोदय। अतः संस्कृत भाषायाः रक्षा संस्कृत प्रचारेणैव भविष्यति। संस्कृत भाषायाः रक्षा संस्कृत संवादेनैव भविष्यति। संस्कृतादान व्यवहाराभ्यामेव तावत् संस्कृतस्य रक्षा भविष्यति। अतः यावन्तोऽपि युवानः, पंडिताः, शोधार्थिनः, शोधार्थिन्यः, विदुष्याः, महिलाः तावत् प्रचारकाः, कार्यकर्तारः, महाविद्यालयेषु विश्वविद्यालयेषु च तावत् कार्यरताः ये सचिवाः, निदेशकाः, कुलपतयः, संस्कृत विभागाध्यक्षाः, ये यावन्तोऽपि तावत् यत्र तत्र कार्यरताः सन्ति, कार्यालयेष्वपि किं वा, ते सर्वे सर्वप्रथमं संस्कृत माध्यमेन वक्तुं क्षमन्ताम् इति मम निवेदन भूयः निवेदनं वर्तते। धाराप्रवाहं संस्कृतं वक्तुं क्षमन्ताम्, न केवलं किंचित गोष्ठ्याम् आदौ किंचित परिचयं संस्कृतेन दत्त्वा पश्चात् कथयन्ति यहाँ अधुना जनानां मुखम् अवलोक्य जनानाम् अपेक्षां तावत् आदाय अहं हिंदी भाषायाम् अवतरामि। एवं मया नैकासु राष्ट्रीय संगोष्ठीषु तावत् दृष्टं वर्तते। अर्थात् संस्कृत माध्यमेन तत्र शोधपत्राणि अथवा संवादाः, भाषणानि वा न जायन्ते, हिन्द्या एव सर्वं जायते तत्र। और तत्र लिखितं भवति संस्कृत शोध संगोष्ठी, राष्ट्रीय संस्कृत शोध संगोष्ठी।
एवं तत्र उट्टङ्कितं भवति, परञ्च सर्वमपि कार्यं तावत् राष्ट्रभाषया सम्पाद्यते। अरे यदा भाषायां आचार्याः सन्तः भवन्तः यदि वक्तुं न प्रभवन्ति सम्यक् रूपेण, तदा कथङ्कारं तावत् संस्कृतं भाष्यमाणं संस्कृतम् अस्माभिः अवलोक्येत। तर्हि भाष्यमाणं संस्कृतं यावत् तावत् मार्गे वीथ्याम् इतस्ततः तावत् अस्माभिः भाष्यमाणं संस्कृतं यावत् नावलोकयिष्यते तावत् संस्कृतं पातुम् अस्माभिः न शक्यते। तर्हि सर्वप्रथमं तु तावत् मम निवेदनं भूयो भूयः एतदेव वर्तते, सर्वविधं संकोचम् अपहाय लज्जां च विहाय दूरध्वनिना वा स्यात् अथवा यत्र कुत्रापि तावत् सम्मेलनं स्यात् तत्र सर्वे कार्यकर्तारः संस्कृत सदस्याः संस्कृत विद्वांसः संस्कृत विदुष्यश्च संस्कृत माध्यमे नैव तावत् भाषन्ताम् इति मम निवेदनं वर्तते। तदैव संस्कृत भाषायाः रक्षा भविष्यति। यदि हिंदी माध्यमेन संस्कृत विषये कार्यं क्रियते तर्हि संस्कृत स्वरूपं तत्र तावत् सम्यक् रूपेण संरक्षितं न भवति। कीदृशी संस्कृत भाषा भवति, संस्कृत संवादेन तावत् कीदृशी अनुभूतिः क्रियते जनैः, ते किं कथयन्ति, केन प्रकारेण संस्कृते जनाः स्वविचारान् उपस्थापयन्ति इत्यपि जनाः न जानन्ति। कर्मकाण्ड पंडिताः, वैदिकाः, पौराणिकाः, प्रवाचकाः तावत् ये विद्वांसाः भवन्ति तेपि तावत् हिंदी माध्यमेनैव कथयन्ति। श्लोकान् अवश्यं तत्र उच्चारयन्ति, ससङ्गीतम् उच्चारयन्ति, तेन ते शृण्वन्ति, किन्तु तत्र भाषायाः प्रचारः न भवति, भाषायां तावत् जनानां प्रवृत्तिः न भवति। अतः अहम् एतदेव वच्मि, यतोहि एतादृशः अयम् अवसरः वर्तते यत् अस्माभिः संस्कृत विषये पौर्वापर्यत्वेन तावत् कश्चित् विचाराः अत्र स्थापनीयः, अस्माभिः किमपि कार्यं कर्तव्यम्, एवं च संस्कृत भाषायाः संवर्धनं कर्तव्यम् अस्ति। विशदीकरणं, व्यापकत्वं संस्कृत भाषायाः यथा भवेत् तथा अस्माभिः तावत् अस्मिन् मञ्चे अत्र विचाराः प्रस्तोतव्याः। अहं तु कथयामि किं संस्कृत सप्ताह अत्र प्रचलति, अरे तत्र सप्तविदुषाम् एव भाषणानि जायन्ते, तेन किम्, अरे प्रतिदिनं कश्चित् विद्वान् तावत् संसूच्य अनेन पटलेन आमुखपटलेन अथवा अन्येन आमुखपटलेन तावत् कमपि विषयम् आदाय वक्तुमर्हति। एवं च कविता ये तावत् संस्कृत माध्यमेनैव तत्र संस्कृतं भारतम् इति आमुखपटले अहं भूयो भूया निवेदयामि, यदि संस्कृत माध्यमेनैव व्याख्यानानि जायन्ताम्, न तु हिंदी माध्यमेन। यतोहि हिंदी भाषया तु हिंदी विद्वांसाः अपि संस्कृतस्य महत्त्वं प्रतिपादयन्ति। किं कथयन्ति भवन्तः, आङ्ग्लविद्वांसाः अपि तावत् भारतीयदर्शनं पठन्ति, आङ्ग्लभाषायां यत् संस्कृतदर्शनं वर्तते तेपि तत्र पठन्ति, वैदिकसाहित्यमहत्त्वं तेपि जानन्ति। किं कथयन्ति भवन्तः, तेपि तावत् व्याकरणस्य संस्कृतव्याकरणस्यापि महत्त्वं जानन्ति। कासु कासु भाषासु संस्कृतव्याकरणस्य तावत् योगदानं वर्तते, तर्हि ते भाषाविज्ञानदृष्ट्या प्रतिपादयन्ति। तर्हि भवन्तः कथयन्तु यत् संस्कृतविदुषी, हिन्दीविदुषी च अथवा संस्कृतविदुष्यां, हिन्दीविदुष्यां वा किमन्तरं, भवन्तः कथयन्तु किमन्तरं वर्तते। संस्कृतभाषामाध्यमेनैव तावत् भवतां परिचयः भवेत्। भवन्तः धाराप्रवाहं संस्कृतं वक्तुं शक्नुवन्तु सम्यक् रूपेण। भवन्तः वैदुष्यदृष्ट्या तावत् अन्यभाषाणां तावत् विदुषाम् अपेक्षया भवन्तः विशेषाः तावत् विशिष्टाः केचन विद्वांसः एवं रूपेण सुपरिचिताः, सुविख्याताः, सुप्रसिद्धाः भवन्तः भवन्तु। यतोहि संस्कृतं देवभाषा, आदिकालीना भाषा वर्तते। तत्रैव अस्माकं सर्वापि तावत् प्राचीना आध्यात्मिकी संस्कृति, लौकिकी संस्कृति तत्र अनुस्यूता वर्तते। संस्कृतं विना तावत् जीवनं शून्यम् अस्ति। यः संस्कृतं न जानाति सः भारतं न जानाति। भारतीय संस्कृतिं, सभ्यतां च तावत् एवं च समाजशास्त्रम्, अर्थशास्त्रं, शिल्पविज्ञानम्, आयुर्वेदं,
ज्योतिषं च रसायन विज्ञानं चापि नैकानि शास्त्राणि सन्ति तानि शास्त्राणि सः ज्ञातुं नार्हति। अतः नवीन दृष्ट्या नवीन वैज्ञानिक दृष्ट्या संस्कृत शास्त्राणां महत्त्वम् आलोडयितुं यदि कश्चित् क्षमते तदर्थं विज्ञान विषयस्य छात्राः भवद्भिः आकारयितव्याः। तयोः यदा तानि शास्त्राणि अवलोकयिष्यन्ति तदा ते नूनं तावत् तानि तथ्यानि ततः निष्कास्य तावत् उपस्थापयिष्यन्ति येन तावत् वर्तमान प्रशासनं वर्तमान केंद्र शासनम् एवं च अन्य अधिकारिणः एवं च विज्ञान भौतिक विज्ञान विषयस्य ये विद्वांसः विदुष्याः वा ते संस्कृत साहित्यात् प्रभाविता भविष्यन्ति। अतः मम एतदेव तात्पर्यं वर्तते यद् यस्मिन् काले समाजस्य याः काश्चिदपि अपेक्षाः भवन्ति तासाम् अपेक्षाणां प्रपूरकं यत् साहित्यं या भाषा वा भवति सा एव भाषा स्वतः सामाजिकैः अङ्गीक्रियते महोदय। तत्र सामाजिकाः प्रेरणीयाः न भवन्ति, ते कथनीयाः न भवन्ति, ते तावत् निवेदनीयाः न भवन्ति, स्वयमेव ते वृण्वन्ति तावत् तां भाषां तत् साहित्यं वा। तर्हि यदि संस्कृत वर्णम् अहं कथयामि यदि कारयितव्यम् अस्ति, यदि संस्कृत भाषा सर्वत्र प्रापणीया वर्तते, यदि संस्कृत भाषायाः तावत् बहु आयामी विकासः भवद्भिः यदि तावत् इष्यते तदा अस्माभिः नूनं वैज्ञानिक दृष्ट्या तावत् संस्कृत साहित्यस्य आरोहणं करणीयमेव भविष्यति। अन्यथा कलादि विषयाः ये सन्ति ते भवन्तः जानन्ति न, संस्कृत भाषा संस्कृत साहित्यादेव अनुदिताः सन्ति। अरे तत्र समाजशास्त्रं किं पाठ्यते, नागरिकशास्त्रं किं साम्प्रतिकमपि नागरिकशास्त्रं पाठ्यते, प्राचीन नागरिकशास्त्रमपि पाठ्यते। और ये कलासंकाये ये विषयाः भवन्ति तावत् ते विषयाः मन्यतां नाम तावत् संस्कृतात् अनुदिताः, संस्कृतात् तत्र गताः, परञ्च ते तावत् किञ्चित् नवीनतया तावत् तत्र ते उपस्थापिताः सन्ति। तर्हि ते जनाः तत्र तं शास्त्रं तत्र सम्यक् रूपेण पठन्ति, ते संस्कृतशास्त्राणि नावलोकयन्ति। तर्हि अस्माकं यानि शास्त्राणि तेषां प्रयोगः तु अद्यतनैः जनैः तावत् विविधविषयकैः जनैः कृतः, किन्तु भाषायाः यत् मूलस्वरूपं वर्तते तस्य स्वरूपस्य काचित् महती क्षतिः जाता वर्तते। अतः भाषायाः मूलस्वरूपस्य क्षतिः न भवेत्, तदर्थं भाषायाः प्रचारः कर्तव्यः। भाषाप्रचारेणैव साहित्ये वाङ्मये तत्र वेदेषु पुराणेषु च तावत् स्वतः एव प्रवृत्तिः तावत् सामाजिकानाम् अध्येतॄणां छात्राणां यूनां युवतीनां च तावत् सद्यः एव तावत् सहसा एव भवितुमर्हति। अतः अन्ते अधिकं न वच्मि। अहं तावत् तस्मिन् दिवसे पर्ह्यः मदीयं व्याख्यानं न जातं, तत्र नेटवर्क बाधा आसीत्, तेन कारणेन मन्ये अद्य तद् व्याख्यानं मन्ये लिखितं भविष्यति। यदा अद्य मया तद् व्याख्यानं देयं वर्तते, किञ्चित् कालात् पूर्वं चन्द्रकान्त दत्त शुक्ल महोदयेन समुदारचित्तेन तावत् समुदारचित्तेन अहं सूचितः यद् अद्य आचार्यप्रवरः रमाकान्तशुक्लमहोदयाः नोपलभ्यन्ते, ते मन्ये कार्यान्तरे व्यापृताः वर्तन्ते। अतः भवन्तः किञ्चित् तावत् सम्बोधयन्तु। तर्हि मया साम्प्रतं यानि कानिचन तथ्यानि मन्मनसि सद्यः तावत् समुपस्थितानि, तानि मया तथ्यानि कानिचन भवतां पुरस्तात् उपस्थापितानि। अतः भवद्भ्यः सर्वेभ्यः अपि विद्वद्भ्यः हृदयेन तावत् प्रेम्णा मया तावत् साधुवादः धन्यवादः प्रदीयते यत् महत् किञ्चित् तावत् विशिष्टं सौविध्यम् अलम्भि अस्माभिः किं भवति पटलम् आमुक्पटलं
यद् अत्र इंटरनेट क्षेत्रे एतादृश सौविध्यं प्राक् नासीत्। गोष्ठीभिरेव कार्यक्रमाः जायन्ते स्म, किन्तु साम्प्रतं तु अतीव सौविध्यं मोबाइल यन्त्रं समक्षम् उपस्थाप्य मुखात् तावत् वक्तव्यम् आरम्भणीयम्। यावत् भवद्भिः वक्तुं शक्यते तावत् सम्यक् रूपेण निस्सङ्कोचं तावत् भाषणं क्रियताम्। तत्र कोऽपि सङ्कोचः न, यतोहि द्वितीयः वक्ता नास्ति, भवानेव वक्ता वर्तते। तर्हि भवान् हार्दं वचः यत् यत् तावत् भवति वर्तते तत् वचः निस्सङ्कोचं भवान् तत्र उपस्थापयतु सम्यक् रूपेण प्रेम्णा। येन अस्माकं तावत् संस्कृतेः, संस्कृतस्य, भारतस्य, भारतीय संस्काराणां एवं च संस्कृतक्षेत्रे कार्यरतानाम् आचार्याणां, सहाचार्याणां, सहायकाचार्याणां, संस्कृतपाठशालाध्यापकानाम्, अध्यापिकानां, यूनां, युवतीनां, बन्धूनां, मित्राणां, सुहृदां च तावत् सर्वेषां च तावत् अभ्युदयः विकासः तावत् जायतां नाम। यतोहि संस्कृतमेव, संस्कृत साहित्यमेव तावत् वक्ति यतोऽभ्युदय निःश्रेयस सिद्धि सधर्म। तर्हि अभ्युदय निःश्रेयसकारकं संस्कृतमेव वर्तते, नान्या काचन भाषा। अतः अहं विशेष रूपेण चंद्रकांत दत्त शुक्ल महोदयाय धन्यवादं प्रयच्छामि प्रेम्णा। यद् तैरद्य मह्यम् अवसरः प्रदत्तः। मह्यम् अवसरः का मह्यं तु पर्यायो तावत् भवद्भिः अवसरः प्रादीयत। भवता मह्यं परह्यः एव चंद्रकांत दत्त शुक्ल महोदयाः भवद्भिर्मह्यं परह्यः एव अवसरः प्रादीयत। परञ्च तावत् तस्मिन् दिने नेटवर्क बाधात्वेन तावत् मया तस्यावसरस्य लाभो न गृहीतः। अद्य भवता तावत् शुक्ल महोदयानां केनचित् कारणेन अनुपस्थितौ मह्यम् अवसरः प्रदत्तः। अहं कृतज्ञोऽस्मि, कृतज्ञतां स्वीयां ज्ञापयामि। धन्यवादं च तावत् प्रयच्छामि, निवेदयामि च। न केवलं शुक्ल महोदयम्, अपि तु यावन्तोऽपि तावत् संस्कृतप्रचारकाः, संस्कृताध्यापकाः, संस्कृताचार्याः सन्ति, स्वयमेव ते स्वमोबाइल किं भवति दूरभाषेण सर्वैः विद्वद्भिः साकं परस्परं वयं मित्रतां स्थापयेम, परिचयं तावत् कुर्याम परिचयं वयं सर्वे सन्निहिताः भवन्तु। अरे सान्निध्यं सन्निधिं तु ज्ञापयन्ति तत्र अध्यापने। अत्र यदि परस्परं व्यवहारे सन्निधिर्न भवति तदा कथंकारं तावत् तत्र संस्कृतस्य विकासः भवितुमर्हति। अतः चंद्रकांत दत्त शुक्ल महोदयेन साकं सर्वेपि यावन्तः विद्वांसाः सन्ति, तेषामपि ये सुपरिचिताः विद्वांसाः सन्ति, ते चंद्रकांत दत्त शुक्ल महोदयान् सूचयन्तु, अरविंद तिवारी महोदयान् तावत् सूचयन्तु। एते तावत् अत्यन्तं सफलाः समर्पिताः संस्कृत प्रचारकाः सन्ति। संस्कृत साहित्य सेविनः एते अहर्निशं तावत् समर्पिताः सन्ति। अहं तु साक्षात् जानामि, अतः अधिकं वक्तुं नोत्सहे। तथापि यथा अत्र हिमांशु वाजपेयी महोदयः लिखति नन्नम्यते, केचित् जयप्रकाश त्रिपाठी जी अस्ति, विहल पांडे जी अस्ति, किमस्ति विशाल पांडे जी अस्ति, हिमांशु वाजपेयी जी अस्ति, अस्माकं चंद्रकांत जी अस्ति, अन्येपि अरविंद तिवारी अपि पूर्वम् अवलोकितः अत्र साम्प्रतमपि वर्तते एवं विचार्यते। एवं च अन्येपि तावत् विद्वांसः अत्र ये श्रोतारः, युवकाः, अध्येतारः अत्र समभवन् श्रोतुं।
तेभ्यः सर्वेभ्यः उपस्थितेभ्यः अनुपस्थितेभ्यः तावत् आत्मीयजनेभ्यः प्रचारकेभ्यः सततं संस्कृताध्ययने अध्यापने च तावत् दत्तचित्तेभ्यः सर्वेभ्यः। हाँ खोल रहे हैं बेटा, खोल, बस बस 2 मिनट। सर्वेभ्यः विद्वद्भ्यः मया भूयो भूयः धन्यवादाः वितीर्यन्ते। एवं च जयतु भारतं जयतु संस्कृतम् एतावता एतावदेव तावत् उक्त्वा मया विरम्यते। नमस्क्रियन्ते तत्र भवन्तो भवन्तः विद्वांसः विदुष्यः संस्कृतानुरागिणः सर्वेपि विद्वांसः भूयो भूयः प्रणम्यन्ते नमस्क्रियन्ते। जयतु भारतं जयतु संस्कृतम्।